श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मका मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः
ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे
भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु
सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः
इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु। ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः
अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु। ईशानः सलिले पाय दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं। सर्वरक्षाकरं सर्वग्रहपीडानिवारणं। दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम्। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात्। उपग्रहाश्चैव मारे भयं चौराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरी। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत। तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतम्। मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहि। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम्। नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबीर्या मैशान्यामीश्वरोऽवतु। ईशानः सलिले पाय दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं। सर्वरक्षाकरं सर्वग्रहपीडानिवारणं। दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम्। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात्। उपग्रहाश्चैव मारे भयं चौराभिचारिणः। इदं कवचमायुष्यं
कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहि सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवीर्या मैशान्यामीश्वरोऽवतु। ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतं मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहि सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षेय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः
सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गगने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीमहामृत्युञ्जय कवचं श्रीमहामृत्युञ्जयार्पणमस्तु ॐ श्रीमहामृत्युञ्जयाय नमः।